अथ शनिस्तोत्रम्। अस्य श्री शनैश्वर स्तोत्र मंत्रस्य दशरथ ऋषिः शनैश्वरो देवता त्रिष्टुप् छन्दाः शनैश्वर प्रीत्यर्थे जपे विनियोगाः। दशरथ उवाच। कोणन्तको रौद्र यमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलाः मन्दसौरिः नित्यस्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरुपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मा शगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यायगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट स्वदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभू भूर्वनत्रयस्य त्राता हरिः सह रते पिनाकी एकस्त्रिधारुग्यजूसामः मूर्ति तस्मै नमः श्रीरविनन्दनाय। शन्याष्टकं यः पठति प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेश्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्वरो मन्दः पिप्पलादेन संस्तुत। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्वरकृता पीडा न कदाचित् भविष्यति। इति श्री दशरथ प्रोक्तं शनैश्वर स्तोत्रं सम्पूर्णम्।